नमस्सर्वेभ्यः सुप्रभातञ्च। अद्य भारतीये नाट्यशास्त्रे उत्तमाङ्गाभिनयं नाम अष्टमे अध्याये 37 दृष्टीनामनन्तरं तारापुटयोः विधेः अनन्तरम् इदानीं भ्रुवः कर्म पश्यामः। उत्क्षेपः पातनं चैव भ्रुकुटी चतुरं तथा कुञ्चितं रेजितं चैव सहजं चेति सप्तथा भ्रुवोरुन्नतिरुत्क्षेपः सममेकैकशोऽपि वा एकस्या वा द्वयोर्वापि पातनं स्यादधोगतं भ्रुवोर्मूलसमुत्क्षेपात् भ्रुकुटी परिकीर्तिता चतुरं किञ्चिदुच्छ्वासात् मधुराय तथा भ्रुवोः एकस्या उभयोर्वापि मृदुभङ्गस्तु कुञ्चितम् एकस्या एव ललितात् उत्क्षेपात् रेजितं भ्रुवः सहजातं तु सहजं कर्म स्वाभाविकं स्मृतम् अधीशां सम्प्रवक्ष्यामि रसभावप्रयोजनम् कोपे वितर्के हेलायां लीलादौ सहजे तथा दर्शने श्रवणे चैव भ्रुवमेगां समुत्क्षिपेत् उत्क्षेपो विस्मये हर्षे रोषे चैव द्वयोरपि असूयिते जुगुप्सायां हास्ये घ्राणे च पातनं क्रोधस्थानेषु दीप्तेषु योजयेत् भ्रुकुटीं बुधः शृङ्गारे ललिते सौम्ये स्पर्शे च चतुरं भवेत् मोट्टायिते कुट्टमिते विलासे किलिकिञ्चिते निकुञ्जितं तु कर्तव्यं नृत्तयोज्यं तु रेचितम् अनाविद्धेषु भावेषु कुर्यात् स्वाभाविकं तथा इत्येवं तु भ्रुवोः कर्म नासा कर्म निबोधत नता मन्दा विकृष्टा च सोच्छ्वासाथ विकूणिता स्वाभाविकी चेति बुधैः षड्विधा नासिका स्मृता नता मुहुश्लिष्टपुडा नन्दा तु निभृता स्मृता विकृष्टा फुल्लितपुडा सोच्छ्वासा कृष्टमारुता विकूणिता संकुचिता समा स्वाभाविकी स्मृता नासिकालक्षणं ह्येतत् विनियोगं निबोधत विच्छिन्नमन्दरुदिते सोच्छ्वासे च नता स्मृता निर्वेदौत्सुक्यचिन्तासु मन्दा शोके च कीर्तिता विकृष्टा तीव्रगन्धात्वश्वासरोषभयादिषु सोच्छ्वासा मधुरे गन्धे दीर्घोच्छ्वासकृतेषु च विकूणिता च कर्तव्या जुगुप्सासूयिदाप्तिषु स्वाभाविकी शेषभावेष्वित्येवं नासिका स्मृता क्षामं फुल्लं च पूर्णं च कम्बितं कुञ्चितं समं षड्विधं गण्डमुद्दिष्टं तस्य लक्षणमुच्यते क्षामं त्ववनतं ज्ञेयं फुल्लं विकसितं भवेत् उन्नतं पूर्णमत्रोक्तं कम्बितं स्फुरितं भवेत् स्यात् कुञ्चितं संकुचितं समं प्राकृतमुच्यते गण्डयोर्लक्षणं प्रोक्तं विनियोगं निबोधत क्षामं दुःखेषु कर्तव्यं प्रहर्षे फुल्लमिष्यते पूर्णमुत्साहगर्वेषु रोमहर्षेषु कम्पितं कुञ्चितं च सरोमाञ्चे स्पर्शे शीते भये ज्वरे प्राकृतं शेषभावेषु गण्डकर्म भवेदिति विवर्तनं कम्बनं च विसर्गो विनिगूहनं सन्दष्टकः समुद्गश्च षट्कर्माण्यधरस्य तु विकूणनं विवर्तस्तु वेपनं कम्बनं स्मृतं विनिष्क्रामो विसर्गस्तु प्रवेशो विनिगूहनं सन्दष्टको द्विचेर्दष्टः समुद्वृत्तः समुद्गकः
इत्योष्टलक्षणं प्रोक्तं विनियोगं निबोधत असूया वेदनावज्ञा हास्यादिषु विवर्तनं कम्बनं वेदना शीतभयरोषजपादिषु स्त्रीणां विलासे बिम्बोके विसर्गो रञ्जने तथा विनिगूहनमायासे सन्दष्टं क्रोधकर्मसु समुद्गस्त्वनुकम्बायां चुम्बने चाभिनन्दने इत्योष्टकर्माण्युक्तानि चिबुकस्य निबोधत कुट्टनं खण्डनं छिन्नं चक्रितं लेहितं समं दष्टं च दन्तक्रियया चिबुकं त्विह लक्ष्यते कुट्टनं दन्तसङ्घर्षः संस्फोटखण्डनं मुहुः छिन्नं तु गाढसंश्लेषश्चक्रितं दूरविच्युतिः लेहितं जिह्वया लेहः किञ्चिच्छेषः समं भवेत् दन्तेर्दष्टे धरे दष्टम् अधैषां विनियोजनं भयशीतज्वरक्रोधग्रस्तानां कुट्टनं भवेत् जबाध्येन सल्लाभभक्ष्ययोगेषु खण्डनं छिन्नं व्याधौ भये शीते व्यायामे रुदिते मृते जृम्भणे चकितं कार्यं तथा लौल्ये च लेहनं समं स्वभावभावेषु सन्दष्टं क्रोधकर्मसु इति दन्तोष्टजिह्वानां करणे चिबुकक्रिया विनिवृत्तं च विधुतं निर्भुक्नं भुक्नमेव च विवृतं च तथोद्वाहि कर्माण्यत्रास्य जानितो व्यावृत्तं विनिवृत्तं स्यात् विधुतं तिर्यगायतम् अवाङ्मुखं च निर्भुक्नं स्यात्भुक्नं किञ्चिदानतं विश्लिष्टोष्टं च विवृतम् उद्व्याख्याक्षिप्तमेव च विनिवृत्तमसूयायामीर्ष्याकोपकृतेषु च अवज्ञाविहृदादौ च स्त्रीणां कार्यं प्रयोक्तृभिः विधुतं वारणे चैव नैवमित्येवमादिषु निर्भुक्नं चाभिविज्ञेयं गम्भीरालोकनादिषु भुक्नं लज्जान्वितेयोज्यं यतीनां तु स्वभावतः निर्वेदौत्सुक्यचिन्तासु तथा विनयमन्त्रणे विवृतं चापि विज्ञेयं हास्यशोकभयादिषु स्त्रीणामुद्वाहि लीलायां गर्भे गच्छत्यनादरे एवं नामेति कार्यं च कोपवाक्ये विचक्षणैः समसाचीकृताद्युक्तं यच्च दृष्टिविकल्पनं तज्ञैस्तदनुसारेण कार्यं तदनुगम्मुखम् अथातो मुखरागस्तु चतुर्था सम्प्रकीर्तितः स्वाभाविकः प्रसन्नश्च रक्तश्यामोऽर्थसंश्रयः स्वाभाविकस्तु कर्तव्यः स्वभावाभिनयाश्रयः मध्यस्थादिषु भावेषु मुखरागः प्रयोक्तृभिः प्रसन्नस्तद्भुते कार्यो वीरशृङ्गारयोस्तथा वीररौद्रमदाद्येषु रक्तस्यात् करुणे तथा भयानगे सबीभत्से श्यामं सञ्जायते मुखम् एवं भावरसार्थेषु मुखरागं प्रयोजयेत् शाखाङ्गोपाङ्गसंयुक्तः कृतोऽप्यभिनयः शुभः मुखरागविहीनस्तु नैव शोभान्वितो भवेत् शरीराभिनयोल्पोऽपि मुखरागसमन्वितः द्विगुणां लभते शोभां रात्राविव निशाकरः नयनाभिनयोऽपि स्यान् नानाभावरसस्फुटः मुखरागान्वितो यस्मान् नाट्यमत्र प्रतिष्ठितं यथा नेत्रं प्रसर्पेत्तु मुखभ्रूदृष्टिसंयुतं तथा भावरसोपेदं मुखरागं प्रयोजयेत् इत्येष मुखरागस्तु प्रोक्तो भावरसाश्रयः अतः परं प्रवक्ष्यामि ग्रीवाकर्माणि वैद्विजाः समानतोन्नता त्रिस्रा रेचिता कुञ्चिताञ्चिता वरिता च विवृत्ता च ग्रीवा नवविधा स्मृता समा स्वाभाविकी ध्यानस्वभावजपकर्मसु नता नतास्यालङ्कारबन्धे कण्ठावलम्बने उन्नताभ्युन्नतमुखी ग्रीवा चोर्ध्वाभिदर्शने
त्र्यस्रा पार्श्वगता ज्ञेया स्कन्धभारे च दुःखिते रेजिता विधुता भ्रान्तभावे मथननृत्तयोः कुञ्जिता कुञ्जिता मूर्ध्नि भारदोगणरक्षणे अञ्जितापस्रतोद्बद्ध केशकर्षोर्ध्वदर्शने पार्श्वोन्मुखी स्याद्वलिता ग्रीवाभङ्गेन वीक्षिते विवृत्ताभिमुखी भूता स्वस्थानाभिमुखादिशो इत्यादि लोकभावार्था ग्रीवाभेदैरनेकथा ग्रीवा कर्माणि सर्वाणि शिरः कर्मानुगानि हि शिरसः कर्मणा कर्म ग्रीवाया सम्प्रवर्तते इत्येतल्लक्षणं प्रोक्तं शीर्षोपाङ्गसमाश्रयम् अङ्गकर्माणि शेषाणि गततो मे निबोधत इति भारतीये नाट्यशास्त्रे उत्तमाङ्गाभिनयं नाम 8मो अध्यायः समाप्तः। धन्यवादः।